सर्वेभ्यो नमो नमः। इतः पूर्वं भवन्तः विविधकाव्यसाहित्यग्रन्थानाम् अध्ययनं कृतवन्तः। भवन्तः स्वरचितनिबन्धानां विषये, तस्य लेखनसंरचनायां विषये च ज्ञातवन्तः। निबन्धोऽयं पर्यावरणविषयकः अस्ति। मानवजीवनं पर्यावरणैः सञ्जायते। सर्वे प्राणिनां जीवानां च पर्यावरणेषु आश्रिताः परिदृश्यन्ते। तस्य महत्त्वं सर्वाधिकं वर्तते। अस्माकं परितः यानि पञ्चमहाभूतानि सन्ति तेषां समवायः एव पर्यावरणम् इति पदेन व्यवह्रियते। मनुष्यो यत्र वसति, खादति, यत् वस्त्रं धारयति, यज्जलं पिबति, यस्य पवनस्य सेवनं करोति, तत्सर्वं पर्यावरणम् इति शब्देन अभिधीयते। वैदिकवाङ्मये उपनिषदादि दार्शनिकग्रन्थेषु प्रकृतिमानवयोः सुसम्बद्धाः सम्यक्तया प्रतिपादितोऽस्ति। तत्र कथितं द्वासु पर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वादवत्य नश्नन्नन्यो अभिचाकशीति। मुण्डकोपनिषदः। पर्यावरणस्य वैशिष्ट्यात् एव पृथिव्यां जीवनं प्राप्यते। एतात् कारणात् एव अस्मिन् ग्रहे मानवीयसभ्यतायाः विकासः जायते। पर्यावृत्तिः पर्यावरणं यत् परितः आवृणोति, आच्छादयति, तत्पर्यावरणं। ये मानवं परितः आच्छादयन्ति, मानवजीवनं च प्रभावयन्ति, ते पर्यावरणशब्देन गृह्यन्ते। तेषु वायुमण्डलं, स्थलमण्डलं, जलमण्डलं तथा रासायनिकतत्त्वानां च संग्रहो वर्तते। एवं पर्यावरणं भौतिकजैविकतत्त्वानां संकलनेन भवति। भौतिकतत्त्वेषु मृत्तिका, जलं, वायुः, प्रकाशश्च सन्ति। जैविकतत्त्वेषु समस्तजीव जगत्, वृक्ष, वनस्पतयश्च सन्ति। इदानीं पर्यावरणशब्दस्य व्युत्पत्तिः। परि आ व्रि ल्युट् इत्यनेन भवति पर्यावरणं। यदा यत्किञ्चिदपि अस्मान् प्रवृणोति, जीवनं च प्रभावयति, तत्सर्वम् एव पर्यावरणम्। एवं सति वन, वृक्ष, सरित्, पर्वताकाश, वायु, जल, पशुपक्षि प्रभृति सर्वं पर्यावरणविषये संश्लिष्टः। संक्षेपेण प्रकृतिः पर्यावरणम् इति अवगम्यते। पर्यावरणम् आङ्ग्लभाषायाम् इकोलॉजी इत्ययं शब्दः जर्मन् शब्दात् इकोलॉजी इति जर्मन् विद्वांसः अर्नेस्ट् हैक्ल् महोदयेन प्रतिपादितः। प्राणिनः चेतनावचेतन वातावरणेन सम्बद्धः। प्राणिना चेतनावचेतन वातावरणेन सम्बन्धः इत्यस्मिन्नर्थे पर्यावरणम् इदं पदं प्रयुक्तम्। पर्यावरणसाधनानामस्यां प्रकृतौ अस्मिन् वायुमण्डले, अस्मिन्नाकाशे च मलिनीषु क्रियासु पर्यावरणसाधनप्रभावज्ञानम्। परितः सर्वतः आसमन्ताद् व्रियते। अनेनेति पर्यावरणम् अनेन सार्धकेन कारणेन वा समस्तम् आच्छाद्यते। तत्कारणाद्वा पृथिवी, तेजो, वाय्वाकाशात्मक महाभूतानामपि पर्यावरणशब्दवाच्या भवति। परि आ उपसर्गपूर्वात् आवरणम् इत्यर्थ वृजधातो परि आ उपसर्गपूर्वात् आवरणमित्यर्थं वृजधातोः भावे णवुल् प्रत्ययात् पर्यावरणशब्दः निष्पद्यते। परि आ इत्युपसर्गो व्रियधातोः वर्णार्थकात् धातोः करणार्थे ल्युट् प्रत्यये युवोरनाकौ इति
यु इत्यस्य स्थाने परि आ व्रि ल्युट् ततः परि आ व्रि अन् इति पर्यावरणम्। अयमर्थः आच्छादनं परितः आवरणम् इत्यस्मिन् शब्दे निहितुं शक्यते। पर्यावरणस्य मुख्यतत्त्वानि। पर्यावरणस्य मुख्यतत्त्वानि प्रकृतिसमुद्भूताः अग्नि आकाश वायु जलं वनस्पति पशुपक्षी मानवाः इत्यादयः सन्ति। पाञ्चभौतिकं जगदेव सृष्टेः स्थूलं रूपं वर्तते तदेव चराचरजगत्स्वरूपे पर्यावरण अधीनम् अस्ति। संस्कृतसाहित्ये पर्यावरणसंरक्षणविषयकं पर्याप्तं चिन्तनम् उपलभ्यते। वेदेषु स्मृतिषु पुराणग्रन्थेषु च पर्यावरणसंरक्षणाय बहुधा निर्देशः प्राप्यते तदत्र समासत उपस्थाप्यते। पर्यावरणसंघटकतत्त्वानि अथर्ववेदे निर्दिश्यते यत् पर्यावरणसंघटकतत्त्वेषु तत्त्वत्रयं प्रमुखं वर्तते। तानि सन्ति आपः जलं वाता वायुः ओषधयः वनस्पतयः च एतानि पर्यावरणं निर्मापयन्ति। त्राणि छन्दांसि कवयो वियेतिरे पुरुरूपं दर्शतं विश्वचक्षणम् आपो वाता ओषधयः तान्येकस्मिन् भुवनम् अर्पितानि। अथर्ववेदः। तत्र जलं रूपरसस्पर्शवत्य आपो द्रवाः स्निग्धाः। जलं वयं नैके स्रोतेषु प्राप्नुमः यथा वर्षा नदी सरोवरः कूपाः वाप्यः इत्यादि। जनसंख्यावृद्धि औद्योगिकता नगरीयविकासैः शुद्धजलस्रोतसाम् अविवेकपूर्णं दोहनं कृत्वा जलशुद्धतायाः अतिक्रमणं कुर्वन्नस्ति। जलं प्रकृतिप्रदत्तं तरलपदार्थः अस्ति। पृथिव्याम् 71% जलं विद्यते। जलं पर्यावरणस्य महत्त्वपूर्णतत्त्वम् अस्ति। जलं जीवनाधारो वर्तते। सर्वेषां जीवानां निर्माणे जलतत्त्वस्य महत्त्वपूर्णयोगदानं विद्यते। समाजे व्यवहारेऽपि कृषिकार्येषु औद्योगिकेषु जलस्य प्राधान्यं वर्तते। जलं विना जीवनं शून्यत्वं विदधते। सम्प्रति विश्वस्मिन् जलप्रदूषणं सर्वाधिकं दरीदृश्यते। वायुः। वायुमण्डले ऑक्सीजनं प्रायशः 21% अस्ति। स्पर्शवान् वायुः। वायुः प्राणमयमस्ति। मानवः एकस्मिन् दिवसे प्रायशः 20,000 श्वासान् गृह्णाति। यदि वायुः शुद्धं न भवति तदा जीवनस्य संकल्पना दुष्करायते। वनस्पति पशुपक्षी जन्तवः। भूमिरेव जनानां जीवनसाधनं। भूमिरेव अन्नादिभिः मानवं पोषयति। यदि भूम्या उर्वराशक्तिः क्षीयते तर्हि खाद्यान्न दुर्लभं भविष्यति। नगरीयकरणैः कृषियोग्याः भूमयः न वर्तन्ते। एतदर्थं मृदा प्रदूषणनिरोधनार्थम् उपायाः करणीयाः। पर्यावरणस्य प्रदूषणम्। पर्यावरणस्य प्रदूषणं महती समस्या वर्तते। वाहनानां प्रयोगे जीवानां हन्येन अणुपरमाणुपरीक्षणेन नगरीयविकासेन वनानां छेदनेन पर्यावरणे नैकानि परिवर्तनानि सञ्जातानि यानि पूर्णमानवसभ्यतायै हानिप्रदानि प्रतीयन्ते। बहुजीवानां विलोपेन वायवीयवातावरणस्य संक्रमणेन जले रासायनिकपदार्थानां सम्मिश्रीकरणेन पर्यावरणं प्रदूषितम्। पर्यावरणस्य अङ्गेषु प्रत्यङ्गेषु च तादृशं नैसर्गिकपरिवर्तनं न भवति यथा
प्रकृतिः व्यवस्थिता। अथवा अपव्ययानाम् अपभ्रंशानां मिश्रीकरणेन दूषीकरणेन यत् परिवर्तनं सञ्जातं तत् प्रदूषणमिति उच्यते। प्रदूषणस्य इदं स्वरूपं मानवं चेतन अचेतनप्राणिनश्च प्रभवित्वा प्रकृत्याः नियमेन व्यवधानं जनयति। पर्यावरणस्य स्वरूपम् इदमेव अस्ति। मानव स्वक्रियाकलापेन अवशिष्टपदार्थानाम् ऊर्जायाश्च विमोचनेन यत् प्राकृतं सन्तुलनं दूषयति तत् प्रदूषणम् इति निगद्यते। प्रमुखप्रदूषणानि सन्ति वायुप्रदूषणं, जलप्रदूषणं, भूमिप्रदूषणं, ध्वनिप्रदूषणम्। तत्र वायुप्रदूषणं वायुमण्डले विविधगैसा विशेषानुपातपूर्वकं सन्ति। ते प्राणिनो जीवनशक्तिं प्रददति। यदि औद्योगिकीकरणेन अन्यैर्वा साधनैः तत् प्राकृतिकम् अनुपातं प्रदूषयन्ति तर्हि वायुप्रदूषणं सञ्जायते। वायुप्रदूषणं मानवस्य स्वास्थ्यं प्रभावयति। कार्बन् मोनोऑक्साइड् गैस् इत्यनेन मानवस्य चिन्तनशक्तिं न्यूनां करोति। अन्यैश्च गैसैः श्वासरोगाः, नेत्ररोगाः, कैन्सर् प्रभृतयोः रोगाः भवन्ति। वायुप्रदूषण ओजनस्तरं दूषयति। तत्प्रभावेण वृक्षवनस्पतीनां च क्षयो भवति। वनस्पतीनां क्षयो मानवजीवनस्य कृते सङ्कटम् उपस्थापयति। कार्यशालानाम् अवशिष्टेन विभिन्नरासायनिकपरीक्षणैः व्यावहारिकदैनन्दिककार्यैः यथा गृहाणां चावशिष्टेन मलमूत्रप्रवाहेण वस्त्रप्रक्षालनैः पानीयं जलं सङ्क्रमयति। तेषां कुप्रभावेण नैके रोगाः जायन्ते। प्रदूषितजलेन विविधोदररोगैः विविधगम्भीररोगाणि समुत्पद्यन्ते। परमाणुपरीक्षणैः समुद्रस्य पर्यावरणं विकृतं क्रियते, येन जलीयजीवजन्तूनां समुद्रीयवनस्पतीनां च हानिः भवति। जलप्रदूषणं जलं मानवजीवनस्य प्रमुखं साधनं वर्तते। पृथिव्याः 70% भागो जलावृतो वर्तते। समुद्रस्य जलं क्षारं भवति, अतः तत्पानार्थम् अनुपयोगि केवलं 3% जलं मधुरं पेयं च वर्तते। तेनैव मानवानाम् अवस्थितिः वर्तते। औद्योगिकयन्त्रालयानां रासायनिकयन्त्रालयानां च यद् अपशिष्टं प्रवाह्यते तद् नद्यादिषु प्रक्षिप्यते। तेन जलं दूषयति। कृषिकार्येषु प्रयुक्ताः कीटनाशकपदार्थाः रासायनिकं खाद्यं च यत् प्रवाह्यते तद् नद्यादिकं प्राप्नोति। तेन जलं दूष्यते। एवमेव गृहापशिष्टा अपि प्रणाल्यादिभिः नद्यादिकं प्राप्नुवन्ति। तेनापि जलप्रदूषणं भवति। औद्योगिकैः उच्छिष्टजले विविधरासायनिकप्रक्रियैः तेषामपव्ययानां जलप्रवाहैः जलदूषणं भवति। प्रदूषितजलपानेन अनेके रोगाः प्रादुर्भवन्ति। तद्यथा पाण्डुरोगः, रक्ताल्पता, अतिसारः, ज्वरादिकञ्च। प्रदूषितजलपानेन गोवृषभमहिषादिपशवोऽपि मृत्युं प्राप्नुवन्ति। वृक्षेषु प्रकाशसंश्लेषणक्रियायाम् अवरोधोऽपि जायते। गङ्गा, यमुना, नर्मदा, गोदावरी इत्यादि प्रमुखनद्यः जलप्रदूषेण अतिक्रान्ताः। भूमिप्रदूषणम् औद्योगिकयन्त्रालयानाम् अपशिष्टं जलं भूमिं प्राप्नोति। तद्भूमेः उर्वराशक्तिं नाशयति।
क्षेत्रेषु अपशिष्टं पदार्थानां प्रक्षेपणेन मृत्तिका प्रदूष्यते। वनानां वृक्षाणां च छेदेन मृदाक्षरणं भवति। ध्वनिप्रदूषणं ध्वनिः विचाराणाम् आदानप्रदानस्य महत्त्वपूर्णसाधनम् अस्ति। सामान्यध्वनिः स्वास्थ्यहेतोः उपयुक्तोऽस्ति, परं तदेव उग्रं कठोरं वा सत् कर्णपीडा कर्णरोगादिकञ्च जनयति। ध्वनिप्रदूषणेन रक्तचापे वृद्धिः, मांसपेशीषु कठोरता, अनिद्रा, श्वासरोगाः, शिरोवेदना प्रभृतयो रोगाः जायन्ते। जगति 50% जनाः तीव्रध्वनिनैव मृत्युं यान्ति। इदानीं पर्यावरणस्य प्रबन्धनं। तत्प्रथमं वायुप्रदूषणस्य निराकरणं। वायुप्रदूषणस्य निराकरणार्थम् एते उपायाः लाभकरा भविष्यन्ति। अधिकधूम्रत्यागपराणां वाहनानां प्रयोगे न्यूनत्वं साधनं। वृक्षाणां छेदनस्य वैधरूपेण निरोधः स्यात्। वृक्षारोपणकार्ये च बाहुल्यं स्यात्। सर्वेपि यन्त्रालयाः नगरात् दूरं स्थापिता भवेयुः। परमाणुविस्फोटे प्रतिबन्धः स्यात्। वायुप्रदूषणप्रभावप्रति जनता जागरूका भवेत्। इदानीं जलप्रदूषणस्य निराकरणं। जलप्रदूषणस्य निरोधार्थम् एते उपायाः आश्रयणीयाः। नगरादीनाम् अपशिष्टजलप्रवाहार्थं प्रणालीव्यवस्था स्यात्। तद् नगरात् दूरम् अपशिष्टं प्रवाहयेत्। कीटनाशकपदार्थानां प्रयोगः स्वल्पः स्यात्। परमाणुविस्फोटेषु प्रतिबन्धः स्यात्। मृतजन्तवो भूमौ निखाता भवेयुः। भूप्रदूषणनिरोधापायाः। कीटनाशकरसायनानां प्रयोगो नियन्त्रितः स्यात्। वृक्षादीनां छेदने प्रतिबन्धः स्यात्। शोधितजलेनैव कृषौ सेचनव्यवस्था स्यात्। गृहस्य अपशिष्टं मलादिकं गोमयादिकं च जैविकखाद्यरूपेण परिवर्तितं स्यात्। असमराज्ये एवंविधप्रयोगैः अधुना सर्वकारेण प्रायोजितः। ध्वनिप्रदूषणनिरोधोपायाः। ध्वनिप्रदूषणनियन्त्रणार्थम् एते उपायाः आश्रयणीयाः। तीव्रध्वनिकारकयन्त्राणां स्थाने सामान्यध्वनिकारकानि यन्त्राणि योजनीयानि। वाहनेषु तीव्रध्वनिकरणे प्रतिबन्धः स्यात्। यन्त्रालयेषु कार्यपराः कर्मकराः कर्णरोगनिरोधाय कर्णेषु किमपि ध्वनिरोधकं प्रयुञ्जीरन्। तीव्रध्वनिकारकेषु यन्त्रादिषु प्रतिबन्धो विधीयेत। इदानीं पर्यावरणस्य संरक्षणं। वायुसंरक्षणं। वायुः जीवनस्य आधारभूतः, अतस्तस्य संरक्षणम् आवश्यकं। वायौ अमृतरूपं प्राणतत्त्वं वर्तते। वायुः सूर्यश्च जगतः रक्षकौ स्तः। वायुः वर्षा अग्निश्च प्रदूषणानि नाशयन्ति। युवं वायो सविता च भुवनानि रक्षतः। अथर्ववेदे। यददो वातते गहे अमृतस्य निथिर्हितः। ऋग्वेदे। वातः पर्जन्य आदग्निस्ते वातः पर्जन्य आदग्निस्ते क्रव्यादमीषीषमन्। अथर्ववेदे। पर्यावरणसंरक्षणे वायुसंरक्षणे ओजोनस्तरसंरक्षणं। वेदेषु महद् उल्बनाम्ना ओजोन् स्तरो निर्दिश्यते। तत्र स्पष्टं निर्दिश्यते यद् ओजोन् स्तरः पृथिवीं गर्भस्थबालकम् इव संरक्षति। तद्दूषणं विनाशयैव भविष्यति। महद् उल्बं स्थविरं यदासीद् येनाविष्टितः प्रविवेशिताभः।
ऋग्वेदे। भू-द्यु-संरक्षणं वेदादिषु द्यावापृथिव्योः संरक्षणस्य महती आवश्यकता निर्दिश्यते। द्यावा भूमि मातृपितृवत् वर्तते, तयोः संरक्षणं सर्वेषां कर्तव्यं। भूमिः सस्यसम्पदां प्रददाति, अग्निः लोहतत्त्वं ददाति, वनस्पतयश्च प्राणशक्तिं ददाति, पृथिवीं दिवं च न दूषय। वेदे बहवः मन्त्राः भूप्रदूषणं परिचिन्तयन्ति। पृथिवी माता द्यौष्पिता। यजुर्वेदे अवतां त्वा द्यावा पृथिवी अवत्वं द्यावा पृथिवी। यजुर्वेदे भूमिष्ट्वा पातु हरितेन विश्वभृत्, अग्निः पिपर्तु अयसा सजोषाः। वीरुत्भृष्टे अर्जुनं सविदानं, दक्षं ददातु सुमनस्यामानम्। अथर्ववेदे पृथिवीं दृहं पृथिवीं मा हिंसीः, दिवं दृह दिवं पाहिंसीः। यजुर्वेदे जलसंरक्षणं जलं जीवनम् अमृततुल्यं भेषजं रोगनाशकं चास्ति, अतस्तस्य संरक्षणं परमावश्यकं वर्तते। जलं सर्वरोगप्रशमनं हृद्रोगनाशकं चास्ति। जलं शक्तिवर्धकं रसायनकं च अस्ति। अप्सु अन्तर्विश्वानि भेषजा। ऋग्वेदे अष्टभ्यन्तरमृतम् अप्सु भेषजं। ऋग्वेदे आपो हृद्योत भैषजम्। अथर्ववेदे आपो विश्वस्य भेषजीः। अथर्ववेदे पद्मपुराणे क्रियायोगखण्डे निर्दिश्यते यद् गङ्गादीनां नदीनां प्रदूषणं महत्पातकम् आवहति। अतो गङ्गादिजलेषु मूत्रं पुरीशं निष्ठीवनं कफादिकम् उच्छिष्टं वा न त्यजेत्। मूत्रं वाथ पुरीशं वा गङ्गातीरे करोति यः, न दृष्टा निष्कृतिस्तस्य कल्पकोटिशतैरपि। पद्मपुराणे पर्यावरणस्य संरक्षणे वृक्षवनस्पतिसंरक्षणं। वृक्षा मानवं जीवनशक्तिं प्रददति, प्रदूषणं च नाशयन्ति। प्राणो वै वनस्पतिः। ऐतरेयब्राह्मण विरुधो वैश्वदेवीः उग्राः पुरुषजीवनीः। अथर्ववेदे वृक्षारोपणं जीवनरक्षणार्थं कार्यम् अस्ति। ऋग्वेदे कथ्यते यद् वृक्षारोपणम् अवश्यं कार्यम्। एते प्रदूषणं निवारयन्ति, प्राणवायुं च ददति, जलं स्रोतांसि च रक्षन्ति। शतपथब्राह्मणे शिव औषधिरूपेण प्रस्तूयते। वृक्षाः कार्बन् डाइऑक्साइड् रूपं विषं पिबन्ति, अमृतरूपं प्राणवायुम् ऑक्सीजन् वितरन्ति। यजुर्वेदे वृक्षादिरूपेण रुद्रः स्तूयते। ओषधयो वै पशुपतिः। शतपथब्राह्मणं नमो वृक्षेभ्यो हरिकेशेभ्यो वनानां पतये औषधीनां पतये नमः। यजुर्वेदे उपर्युक्तपाठे अवगम्यते यत् संस्कृतवाङ्मये अनेकेषु ग्रन्थेषु अनुकूलप्राकृतिकपरिवेशः, विश्वहितं, सामाजिकसम्प्रीतिः, राष्ट्रीयसंज्ञानं, सौख्ययुतं जीवनयापनम् इत्यादयः नैके विषयाः विशदीकृताः। ये उदाहरणाः अत्र प्रदर्शिताः तत्समस्तं दिग्दर्शनमात्रं सन्ति। पर्यावरणे प्रतिकूले सति अथवा प्रदूषिते सति संवृत्ते प्राणिनां दैहिकमानसिकसर्वविधप्रकारेषु समुद्भूता हानिर्विद्यते। तदा वैयक्तिक पारिवारिक सामाजिकक्षेत्रेष्वपि प्राणिनां विकासः प्रतिहतो भवति। अनुकूलपर्यावरणं राष्ट्रस्य
महोत्कर्षं जनयति, मानवजीवनं समुन्नयति, पुष्णाति च। संस्कृतवाङ्मये सत्कर्मप्रवृत्त्या दुष्कर्मनिवृत्त्या च पर्यावरणस्य सुस्थत्वं सुविमलत्वं च प्रदर्शितं। वस्तुतः समाजसम्बद्धेषु विविधकार्येषु समुज्ज्वलां दिशां प्रति अस्माकं दृष्टिर्निर्धेया। अस्मिन् विज्ञानकाले मानवकृतप्रकृतिविरोधिकारणात् पर्यावरणे नानाप्रदूषणानि जायन्ते, वनानि उच्छिद्यन्ते, जलानि दूषितानि क्रियन्ते, वन्यजन्तवो निर्ममरूपेण हन्यन्ते, जलजीवाः गगनचारिणः पक्षिगणाः अपि विनाशाः भवन्ति। नैके पारमाणविकयन्त्रणां परीक्षणैः भूमौ समुद्रे गगने च दुरवस्था सञ्जायते। नगरेषु वाहनचालनेन जनितैः उद्योगजनितैश्च धूमैः कीटनाशकरासायनिकपदार्थादिव्यवहारेभ्यः जलवायुरपि प्रदूषितः। पर्यावरणे प्रदूषिते सति मानवानां जीवने अस्वस्थता, व्याधिव्यापकता, मानसिकी अशान्तिः, पारिवारिकक्लेशः, सामाजिककालुष्यं चेति इत्यादीनि बहूनि अरुचिकराणि तत्त्वानि आपतन्ति। अतः साम्प्रतिके समाजे सुसंस्कारस्य महतीम् आवश्यकता अनुभूयते। अस्यां स्थित्यां वैदिकमहती वाणी पर्यावरणविषयकं विविधं तत्त्वं प्रतिपादयन्ति। समुत्तममार्गप्रदर्शिनी सती विश्वमङ्गलकारिणीं मधुमयीं वार्तां वितनोति। आधुनिकपरिप्रेक्ष्येऽपि संस्कृतसाहित्यं मानवजीवने युगोपयोगि नित्यनूतनमुपकारकं राराजते। इदानीम् अग्रिमे पाठे भवन्तः सङ्गणस्य परिचयः इति विषयको निबन्धः पठिष्यन्ति। धन्यवादः।